रत्नवशोभितः दृश्यन्तरथमारूढा देवी हवनसमाकुला शङ्खं चक्रं गदां शक्तिफलं च मुसलायुधं खेटकं तोमरं चैव वरसंतासमेव च कुन्तायुधं त्रिशूलं च सार्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्त्यधादित्थं देवानां च हिताय वै नमस्तेऽस्तु महारुद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनि त्राहि मां देवि दुष्प्रेक्ष्य शत्रूणां भयवर्धिनि प्राच्यां रक्षतु मामयूर्यग्नय्यामग्निदेवता दक्षिणे वतुवाराहि नैर्वां सर्वधारिणि प्रतीच्यां दारुणी रक्षेद्वायव्यां भूतवाहिनि उदीच्यां वादुगोमानि ऐशान्यां सुधारिणि ऊर्ध्वं ब्रह्माणि रक्षतस्तात् वैष्णवी तथा एवं दशदिशो रक्षा चामुण्डा जया चाग्रहपातु विजया पातु पृष्ठतः अजिता मम दक्षिणे च पराजिता शिखामुद्युदिति रक्षतु मामुद्धिनवस्थिता मालाधरिदलाने च भुवौ रक्षतु त्रिनेत्रा च भुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषर्मध्ये श्रुतयधरवासिनी कपलौ कालिका रक्षति कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उदरष्ठे च चर्चिका अधरे चामुलकुला जिह्वायां च सरस्वती दन्तां रक्षतु गोमारी कण्ठदेशे च चण्डिका भण्डिका पितृभण्डा च महामाया च कालुके कामाक्षि रक्षति वायुं सिंहमङ्गला ग्रीवायां भगवतां च पुष्पधनुर्धरी कवचेनावलोनियं यत्र यत्र विवक्षति तत्र तत्राफलाभस्य विजयः सर्वकामिकः यं चिन्तयते कामान् तं त्वं प्राप्नोति निश्चितं परमैश्वर्यमूलं प्राप्स्यते भूयः निर्भयो जायते मर्त्य संग्रामेऽस्य पराजितः त्रैलोक्ये तु भवति विजयः कवचेनावलोकः इदं कुलेभ्यः कवचं देवानामपि दुर्लभम् गोपनीयप्रयत्नेन सर्वविरूपाणि यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमूलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्य संग्रामेऽस्य पराजितः त्रैलोक्ये तु भवति कवचेनावलोकः इदं कुलेभ्यः कवचं देवानामपि दुर्लभम् यः पठति प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवीकलहवेतस्य त्रैलोक्यस्य पराजितः जीवते वर्षशतं साग्रमपमुक्तविवर्जितः नश्यन्ति व्याधयः सर्वे दूता विस्फोटकादयः स्थावरपर्यन्तमं चैव कृत्रिमं च अपि तद्दिशं अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूधराचेतराश्च बलराश्च उपदेशिका सहजाकुलरामाला डाकिनी सागिनी तथा अन्तरिक्षतरा घोरा डाकिन्यश्च महाबलः ग्रहभूतविशालश्च तक्षकभगवानसः